प्रिय भक्तों, आज हम आपके लिए धन प्राप्ति के लिए एक खास मंत्र लेकर आए हैं। यह मंत्र धन के स्वामी, धन के राजा श्री कुबेर जी का मंत्र है। यह ऐसा मंत्र है जिससे आपकी गरीबी जड़ से खत्म हो जाएगी। यदि आपका घर और आपकी जेब सब खाली है, कहीं भी पैसा नहीं है, धन नहीं है, आपको पैसा चाहिए, धन चाहिए, तो आप इस कुबेर मंत्र को 21 बार सुन लीजिए। पहले ही दिन से इस मंत्र का असर दिखाना शुरू हो जाएगा और आप कंगाल से धनवान बन जाएंगे। आप इस बात का यकीन करिए, यदि आप पूरी श्रद्धा और विश्वास से कुबेर भगवान के इस मंत्र को बिना किसी बाधा के, बिना किसी रुकावट के 21 बार लगातार सुनते हैं, तो आपका घर धन धान्य से भर जाएगा। भगवान कुबेर की कृपा आपके ऊपर सदैव बनी रहेगी। तो आइए सुनते हैं कुबेर भगवान के इस दिव्य और चमत्कारी शक्तिशाली मंत्र को। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः। श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु ते। मम कुबेराय धनस्य प्रदाय भगवन् प्रार्थयामः श्वेताम्बरं वितेश्वराय सिद्ध्यर्थे च नमोऽस्तु।